ॐ श्रीबटुकभैरवस्तोत्रम्। ॐ अस्य श्रीबटुकभैरवस्तोत्रमन्त्रस्य बृहदारण्यकऋषिः अनुष्टुप् छन्दः। श्रीबटुकभैरवो देवता वं बीजं ह्रीं शक्तिः ॐ कीलकम्। श्रीबटुकभैरव प्रीत्यर्थे पाठ जपे विनियोगः। ॐ ह्रीं बटुकाय आपदुद्धारणाय कुरु बटुकाय ह्रीं। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रदः क्षेत्रपालश्च क्षेत्रज्ञः क्षत्रियो विराट्। श्मशानवासे मांसासे खर्परासे स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालकालशमनः कलाकाष्ठा तनुकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गलोचनः शूलपाणे खड्गपाणे कंकाले धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारे च धनवान् प्रेतिभावितः नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाले च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयो डिम्भः शान्तः शान्ताजनप्रियः बटुको बटुकवेषश्च खट्वाङ्गावरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्ते निधिश्चज्ञान् चक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशकः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारि मुण्डे च नागयज्ञोपवीतवान् दृम्भणो मोहनस्तम्भे मारणश्चोभणस्तथा शुद्धनीलाञ्जना प्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्गनाथो बालो बालापराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतो निषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वशे सर्वसिद्धिप्रदो वैद्यो प्रभुर्विष्णुरितेवहे अष्टोत्तरं शतं नाम्नां भैरवस्य महात्मनः श्रीबटुकभैरव देवता प्रियन्तां न मम।